विद्याबलं देवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियोगः स्मरामि लाभस्तेजां जयस्तेजां कुतस्तेजां पराजयः एरामिन्द्रिवरस्यामोर्धयस्तो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्वानितिर्मतिर्मम अनन्याचिन्तयन्तो मां ये जना वयुरपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अस्मदैरकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्रयस्त्रीमुनीश्वरः देवादिसन्तु नाचद्धिं ब्रह्मेशान जनार्दनं वेश्वेशं माधवं दण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका विद्याबलं देवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियोगः स्मरामि लाभस्तेजां जयस्तेजां कुतस्तेजां पराजयः एरामिन्द्रिवरस्यामोर्धयस्तो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्वानितिर्मतिर्मम अनन्याचिन्तयन्तो मां ये जना वयुरपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अस्मदैरकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्रयस्त्रीमुनीश्वरः देवादिसन्तु नाचद्धिं ब्रह्मेशान जनार्दनं वेश्वेशं माधवं दण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका